रत्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवलं तदेव लक्ष्मीपते सुमुख जगदन्तस्य कपिलवचकन्नकः लम्बोदरस्य विकट विघ्नाश विनायक धूम्रकेतु गणालस्य भालचन्द्र गजाननः दयितै नामानि जपणे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सङ्कटस्यैव विघ्नतस्य न जायते। वक्रतुण्ड महाकाय कोटिसूर्यसमप्रभो निर्विघ्नं कुरु देव सर्वकार्येषु सर्वदा। वाणी पूर्णनिशाकर्पूरकुन्दप्रभां चन्द्रार्धाङ्गिकमस्तकां निजगृहदेवादरात् वीणामखण्डकलश विभ्रान्ततुङ्गस्तनि देवी हीरावरणरुश्रहंसाधीरूढं भजे। ॐ श्रीमन्महागणाधिपतये नमः। वाणी हिरण्यगर्भाभ्यां नमः। लक्ष्मीनारायणाभ्य नमः। सचिपुरन्दरभ्य नमः। उमामहेश्वराभ्यं नमः। मातृपित्रोः चरणकमलेभ्यो नमः। इष्टदेवतेभ्यो नमः। स्थानदेवतेभ्यो नमः। असङ्ख्याता सहस्राणि च रुद्राधूम्नां तेषां सहस्रयुगनिवधन्नानि सर्वेभ्यो देवेभ्यो सर्वाभ्यो देवेभ्यो नमो नमः। श्रीमन्महागणाधिपतये नमो नमः। तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयः दिवीव चक्षुराददम्। ॐ श्रीमन्नारायणाय नमः। केशवाय नमः। ॐ माधवाय नमः। विष्णवे पुण्डरीकाख्याय नमो नमः। ॐ अपवित्रो पवित्रवा सर्वावस्थागतो विवा जस्वरे पुण्डरीकाख्यं सर्वाभ्यन्तरे शुचिः पापहं पापकर्माः पापात्मा पापसम्भव त्राहि मञ्चो विरूपाख्यो सर्वपापो हर हरि सर्वदुःखो हर हरि सर्वक्लेशो हर हरिं बडवन्द्रस्य ब्रह्मा विष्णुश्वरो ऋषयोः रुद्रधामसन्नासि बडु ब्रह्मा विष्णुश्वरोः देवता बडुग्रहणे विनियोगः। श्रीं ह्रीं क्लीं वटुकाय नमः। श्रीं ह्रीं क्लीं वटुकाय नमः। श्रीं ह्रीं क्लीं वटुकाय नमो नमः। चन्द्रस्य महापुण्य पवित्र पावनासनम् आपदां हरते नित्यः लक्ष्मीर्वसति सर्वदा गन्धधारणं च कृत्वा चन्द्रमङ्गलाय नमः। गङ्गाय नमः। जमुनाय नमः। गोदावर्ती नमः। जलबिम्बाय विद्महे मीनुरूपाय धीमहि तन्नो जलं प्रचोदयात्। ॐ जलबिम्बाय विद्महे मीनुरूपाय धीमहि तन्नो जलं प्रचोदयात्। ॐ जलबिम्बाय विद्महे मीनुरूपाय धीमहि तन्नो जलं प्रचोदयात्। ॐ नमः हङ्ग इति हिङ्ग द्रव्यसंस्कारं च कृत्वा ॐ भूर्भुवस्वः तत्सवितोर्वरेण्यं भर्गो देवस्य धीमहि धियो नः प्रचोदयात्। वयोपृथिव्यं ओषधीषु वदिव्यन्तरिक्षे वधाः प्रविशन्ति महति क्षीर दधिकरणकारी सज्जनस्वादिनः सुरभिरवखाकरत् प्रणयागुं सीतारिषोधि ॐ तेजसि शुक्रमस्य रङ्घामासि विरं देवानामनुष्टं देवजनति घृतं मधुमातारुताय ते मधुकिरन्ति हिन्दर्व माधीनो सन्तोषधिङ्गत्वामङ्गं प्रशिषते वत्सविष्णुवर्च मघवान् शृणुमं प्रियो च हि शर्करा भूर्भस्व तत्सवितोर्हरवरेण्यं भर्गो देवस्य धीमहि धियो नः प्रचोदयात्। ॐ भूर्भस्वः तत्सवितोर्वरेण्यं भर्गो देवस्य धीमहि धियो नः प्रचोदयात्। ॐ भूर्भस्वः तत्सवितोर्वरेण्यं भर्गो देवस्य धीमहि धियो नः प्रचोदयात्। विद्यावेदी समाप्यो देव हर्षावहरीन्द्रं जोबेन समाप्यो देहे प्रणीताः रत्ननाम्। ରାମଜୀ ସାଇଲେଣ୍ଟ ଅଛି। ବରପାଟି କାଟିଦେବା ଆଜି। ଆଜ୍ଞା ହଁ, କାଟିକି ମନ୍ଦିରକୁ ନେଇଯିବ। ସେ ବରପାଟି କାଟିବୁ ଟିକେ। ମୁଁ କହିଛି କାଟିବାକୁ। ଆଉ ଛୋଟ ଗିନା। ଛୋଟ ଗିନା ଗୋଟେ ଦିଅ। ଓ ଛୋଟ ଗିନା। ॐ ईक्षणं वीक्षणं प्रोक्षणं चैव ताडनमगुन्धनधेनोर्महाद्रा च ताडत्रयं च हरविधाय ॐ भूर्भुवस्त्वहं ॐ नमस्ते भूरूपाय विष्णवे परमात्मने श्रीमन् सत्यनारायणाय नमः सङ्गमङ्गाय समहिष्टाय नमः। एतदमृतात्मन विद्यार्थे नुजामि स्वाहा न विद्यन्ते हे आतवनिं प्राणाय उदाह्मनाय स्वाहा नमः प्रमुखार्थे आतवनिं। ॐ श्रीमन् सत्यनारायणाय नमः सुप्रसन्नो वरदो भव। ॐ भूर्भुवस्त्वः ॐ ह्रीं श्रीं षष्ठिदेव्यै नमः। षष्ठिदेव्यै ध्यायामि ध्यानवस्तु समर्पयामि नमः। ॐ भूर्भुवस्त्वः सप्तचिरञ्जीवी नमः। ध्यायामि ध्यानवस्तु समर्पयामि नमः। हे देवताभ्य नमः। इहागच्छेदिष्टत्राधिष्ठानं ब्रह्मपूजागुणसमुद्रावरश्रं षष्ठिदेवी सहिता सप्तचिरञ्जीवी गन्ध नमः। नानाविधानि पुष्पाणि हिरवौषट् धूपमाघ्रपयामि साक्षात् दीपं दर्शयामि। पुष्पाणि ईक्षणं वीक्षणं प्रोघणं चैव ताडनवगुण्ढन धेनोर्महाद्रा चन्द्रकृणानि ताळत्रिञ्च दिग्प्रविधाय षष्ठिदेवी सप्त चिरञ्जीवी नमः तथा भागं एतदमृतात्मकनविद्यार्थेः निवेदयामि स्वाहा। षष्ठिदेव्यै नमः सुप्रसन्नः वरदा भवं वाञ्छितः देहि देवेशि वाञ्छार्थः फलप्रदः पुष्पाञ्जलिदं देवीः रुहाणं च सुरेश्वरी षष्ठिदेवी सहिताय सप्तचिरञ्जीवी नमः सुप्रसन्नः वरदो भवं। नमस्ते बहुरूपाय विष्णवे परमात्मने श्रीमन् सत्यनारायणाय नमः। नमस्ते बहुरूपाय विष्णवे परमात्मने श्रीमन् सत्यनारायणाय नमः। नमस्ते बहुरूपाय विष्णवे परमात्मने श्रीमन् सत्यनारायणाय नमः। ओं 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 नमस्ते बहुरूपाय विष्णवे परमात्मने श्रीमन् सत्यनारायणाय नमो नमः। लक्ष्मीसहिताय सत्यनारायणाय सुप्रसन्नः वरदो भवं। विश्वक्षणाय नमः चन्दनविद्यार्थे निदामि स्वाहा। विश्वक्षणाय सुप्रसन्नो वरदो भव। भोगिफलो दिव्यो नागवल्ली ललितङ्गेणादि च संयुक्तो ताम्रवैलान्तं लन्ते आचमनीयम्। अन्नी अन्नी बस्ता बस्ता विरक्त ईक्षणं वीक्षणं प्रोक्षणं चैव ताडनवन्धनधेनुवाहं ताळत्रिञ्चोः दिवृधाय ॐ तप्तगन्धनसङ्गासंरविकोटिसमपुहो नीराजं मया देव गृहाणं च हरिपुरं अङ्घुरोत्तमनुते हरुणानो आदित्यनोर्धमिन्द्राय दशकवाग्रामदेवताय नमः नमस्कारेवदेवताभ्यो नीराजं समर्पयामि नमः। ॐ घोषदुर्गाराधं नीराजं समर्पयामि नमः। नमस्ते बहुरूपाय विश्वरात्रे श्रीसत्यनारायण नीराजं समर्पयामि नमः। आदित्यानोर्धनीराजं समर्पयामि नमः। मातृदेवताभ्यो नमः। एतनीराजं समर्पयामि संख्याता सहस्राणि देवताधम्मा एकां सहस्रयोजनैव सन्नानि नमसि सर्वेभ्यो देवेभ्यो सर्वाभ्यो देवेभ्यो नमः। नीराजं समर्पयामि नमः। देव पुष्पेणाभ्यो च संज्ञा आर्द्रमुद्रां प्रदर्श्य धारं दत्त्वा मुखवासः पृषदेव पुष्पेणाभ्यो च मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनं मङ्गलं पुण्डरीकाख्य मङ्गलाय तनो हरि माधव माधव विष्णु माधव माधव हरि स्वन्ति साधवित्यं सर्वकार्येषु माधवं। फलदा भवन्तु शुभं भवतु शुभं भवतु शुभं भवतु। ସେ ଭାଇନାଙ୍କ ପାଖରେ ମୂଳରୁ କାନ୍ଦି ନାହିଁ ନାଇଁ କି ମନ୍ତ୍ର ପଢିଲା ବେଳେ ଆଣ ଆଣ ଚିହ୍ନ ଅଛି ଅନି ଆଣେ ଆଣେ ନେଇଆ ନେଇଆ ଜାଣି ଭଲ ଦେଖୁଛି। କଣ କରୁଛନ୍ତି ଏମାନେ ସବୁ ଆଜି? ଖାଅ ଧ ଧ ଧ ଧ ଧରନ୍ତି ଜାଣିଲି ଖାଲୋ ଧରନ୍ତି।